ओम नमो भगवते वासुदेवाय। दशकम 66 गोपीजन आह्लाद। उपयातानां सुदृशां कुसुमायुधबाणपात विवशानां अभिवांछितं विधातुं कृतमतिरपि ताजगाथवाममिव। गगनगतं मुनिनिवहं श्रावयितुं जगिधकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपां वाणीं एणीदृश परं दीना करुणा सिंधो परित्यजे त्यतिचिरं विलेपुस्ता तासां रुदितैर्लभितै करुणाकुलमानसो मुरारे त्वं ताभिस्सवं प्रवृत्तो यमुना पुलिनेषु काममभिरन्दुम्। चन्द्रकरस्यन्दलसलसुन्दरयमुनातडान्दवीधिषु गोपीजनोत्तरीयै आपादितसंस्तरोऽन्यषीदस्त्वम्। सुमधुरनर्मालबनै करसंग्रहणैश्च चुम्बनोल्लासै गाढालिङ्गनसङ्गै त्वम् अङ्गनालोकम् आकुलीचकृषे वासोहरणदिने यत् वासोहरणं प्रतिष्ठुतं तासां तदपि विभो रसविवशस्वान्दानां कान्ता सुभ्रुवामदथा। कन्दलितकर्मलेशं कुन्दमृदुस्मेरवक्त्रपाधोजम् नन्दसुता त्वां त्रिजगल्सुन्दरमुपगुह्या नन्दिता बाला। विरहेष्वङ्गारमय शृङ्गारमयश्च सङ्गमेघित्वम् नितरामङ्गारमय तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधातुङ्गपयोधरसाधुपरीरम्भलोलुपात्मानम् आराधये भवन्तम् आराधये भवन्तम् पवनपुराधीश शमया सकलगदान् सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्द गोविन्द।